नमस्ते देवी कल्याणी महिषासुरमर्दिनी नानारूपधरे माये नमस्ते शुभकारिणि महिषासुरमर्दिन्यै नमः। नाम्नि एव इदं स्वरूपम् अवगन्तुं शक्नुमः। महिषस्य संहारकर्त्री देवी महिषमर्दिनी इति। देवजातायाः उत्पत्तिं ज्ञात्वा महिषासुरः स्वकीयान् सर्वानपि असुरान् समाकलय्य सर्वैः सैनिकैः सह तद्देशं समागच्छति। तेन सह तस्य सहचराः बहवः भवन्ति। तेषु सहचरेषु बिडालः, रुदग्रः, रसिलोमः, चिक्षुरः इत्येवम् अनेके असुराः लोकपीडकाः आगच्छन्ति। एवं रूपेण महिषासुरस्य सेनाबलम् अत्यन्तम् अपारं दृश्यते। तस्य कारणात् सागरे कल्लोलः दृश्यते, पर्वतेषु कम्पनं दृश्यते, समग्रा पृथिवी क्षुब्धा भवति। महिषासुरस्य सैन्यं देव्याः उपरि बाणानां वर्षणमेव करिष्यति, परन्तु ते सर्वेपि दैत्यबाणाः देव्याः बाणैः क्षणार्धेषु नष्टाः भविष्यन्ति। एवं रूपेण भगवती सर्वानपि असुरान् संहरन्ती स्वस्य चक्षुदृष्ट्या खड्गेन सर्वैश्च अन्यैः आयुधैः समग्रसैन्यस्य नाशनं करोति। तस्याः स्वरूपं द्रष्टुमशक्ताः बहवः सैनिकाः युद्धरङ्गात् पलायनं कुर्वन्ति। तदनन्तरम् अन्ये सहचराः ये आसन्, रसिलोमः, रुदग्रः इत्यादयः, ते सर्वेपि स्वकीयं स्वकीयं रथं समारुह्य तत्र आगच्छन्ति। परन्तु सर्वेपि ते असुराः देव्याः पुरतः स्थातुम् अशक्ताः, क्षणार्धे एव नष्टाः भवन्ति। तदनन्तरं स्वयं महिषासुरः युद्धरङ्गमागच्छति। तं महिषासुरं देवी महिषमर्दिनी संहरति इत्यत्र अद्यतनं देव्याः स्वरूपं महिषमर्दिनी इत्येतत् अस्माभिः अवगन्तुं शक्यते। तादृशी महिषमर्दिनी देवी अद्य सर्वैः आराधिता सति सर्वानप्यस्मान् त्रैशीष्ट इत्याशंसे। अग्रिमं स्वरूपं श्वस्तनकथायाम् अवगच्छामः। धन्यवादः।